श्रीमते रामानुजाय नमः। अंध भाषा ले चलना, हिंदी ले चल रही रहे। भारत देशे प्राचीन वेद ग्रंथेष्वेव युग युगान्तरात् पूर्वं कल्पकालात् पूर्वमपि भारतीया संस्कृतिः, भारतीय राज्यं, भारतीय राष्ट्रं, राष्ट्रस्य अनुकूलतया चतुरंगसैन्यानि, नौकाः, विमानानि, नानाविधशकटाः आसन्। तद्विषये भोजराजस्य युक्तिकल्पतरुः एवं संग्रामविजयोदयः इति ग्रन्थः अस्माभिः अवश्यं द्रष्टव्यः। तत्र विमानविषये मया एकः श्लोकः बाल्ये पठितः संग्रामविजयोदयात् स्मरणे यावद्भवति तावद्वदामि। लघुदारुमयं सुमहाविहगं परिकल्प्य च तत्र च पादरसम् इति अर्धश्लोकमात्रं स्मरणे भवति। एवं भोजराजा महाराजः अन्तिमकाले स्वरचितात् विमानात् धारानगरात् विन्ध्यारण्यं प्रविश्य तत्र विन्ध्यारण्ये योगसिद्ध्या रामायणश्रवणं कृत्वा तदनुसन्धानेन शरीरवियोगं प्राप्य सद्गतिं अलभत। एवमयं विषयः मध्यप्रदेश नागौर यूनिवर्सिटी प्रकाशिते एकस्मिन् मासिकपत्रिकायां पुस्तके श्लोकरूपेण गद्यरूपेण कश्चन भागः भूर्जपत्रादिषु लिखितः प्रकाशितः मया दृष्टः। भोजराजस्य अन्तिमस्थितिः एवं। तादृशविमानं कथं प्रयुङ्क्ते इति दर्शनार्थमहं कदाचित् मम कुटुम्बेन सह इन्दूरनगरं गत्वा गीताजयन्ती उत्सवे अन्वीय धारानगरं गत्वा ततः सोमनाथं गत्वा तत्र गंगवाल इति प्रदेशम् अपि दृष्ट्वा भोजराजविषये कर्नाटकभाषायां ग्रामे काचन गानगाथा बाल्यात् श्रुता। तद्विषये संशोधनं कर्तुम् एवं भोजराजस्य सरस्वती भवनं द्रष्टुम् एवं विमानप्रयोगे एकः लघुपर्वतः अस्ति। तत्र विमानम् उपरि स्थापयित्वा तत्र विमानं यथा आकाशे डयते तादृशस्थलं मया दृष्टम्। इदानीं सर्वे मुस्लिमाः तत्र वसन्ति। भोजराजेन
अस्माकं पूर्वेभ्यः अयम् इदं स्थानं दत्तम् इति वदन्ति। एवं सरस्वतीभवनमपि पार्श्वे भित्तिपार्श्वे तत्र मुस्लिमानां मस्जिद् संयोजिता वर्तते। यथा इदानीं विश्वनाथमन्दिरे काश्यां ज्ञानवापी स्थाने मुस्लिमानाम् आक्रमणं, तथा भोजराजस्य सरस्वतीभवनेपि। सरस्वतीभवनं शिलामण्टपम्, अन्तः कोऽपि गन्तुं न शक्नोति। धनं द्रव्यं वस्तूनि बहिः स्थापयित्वा केवलं वस्त्रमात्रेण अन्तर्गन्तव्यं। लोह अंशः कोऽपि शरीरे न स्यात्। तत्र कश्चन भटः पोलीस् सैनिकः भवति। सः अन्तः गत्वा पुनः आगमनपर्यन्तम् अस्माकं पदार्थान् रक्षति। भोजराजस्य शासनद्वयं शिलाफलकं तत्र अस्ति। मुस्लिमाः नूतनं कञ्चन शासनं स्वलिप्या लिखित्वा भोजराजेन सरस्वतीमन्दिरं मुस्लिमस्य वशे दत्तम् इति भोजराजनाम्ना शासनं कूटशासनं दर्शयन्ति। किञ्च एकं सिंहासनमिव प्राचीनं दारु सिंहासनं प्रदर्श्य इदमेव विक्रमादित्यस्य सिंहासनम् इति तत्र लिखित्वा स्थापयन्ति। एतत् सर्वम् अस्माकं विचारार्हं। केन्द्रसर्वकारः शतसंवत्सरेभ्यः अस्मिन् विषये न्यायालये व्यवहारे मुस्लिमानामेव आनुकूल्यं कृतवान् सर्वकारः इति मया श्रुतम्। एवं भोजराजस्य प्रदेशाः गंगवाल बस् स्टैण्ड् अस्ति इन्दूर् नगरे। गंगवाल विषये अस्माकं मेलुकोटे क्षेत्रे समीपे गंगवाडी ग्रामः अस्ति। पूर्वं राष्ट्रकूटानां राजधानी आसीत्। तत्र लोकपावनी नदी प्रवहति। तत्र कश्चन ग्रामः, तत्र एका पद्यं पठ्यते। ಎದ್ದು ನಿಂತನು ಚೋಳರಾಯನು, ಸುತ್ತ ನಿಂತರು ಕರಿಯ ಬಂಟರು ಗಂಗವಾಲದಲ್ಲಿ. एवं गंगवाड़ी जनाः भोजराजस्य अनुकूलाः तस्य रक्षकाः आसन्। कर्नाटकस्य राजा जयसिंहः, गुर्जर अहमदाबाद राजा भीमराजः उभौ मिलित्वा भोजराजं परास्तं कृत्वा धारानगरम् अग्निसात्कृत्य मुस्लिमानां साह्यं कृतवन्तौ इति चरित्रम्। चालुक्य जयसिंहस्य शासनम् एवमस्ति। अहं तैलपवंश्यः तत् सार्थकं कृतवान्। मम वंशं तैलं प्रक्षिप्य धारानगरं दग्धवान् इति स्वकीयां कीर्तिं शिलाशासने लेखयति जयसिंहः, चालुक्य जयसिंहः। एवं शासनं मया पठितम्। एवं भोजराजस्य अन्तिमसमये सः योगिराजः योगशास्त्रस्य व्याख्या रहस्यानि लिखितवान्।
यः बाल्ये कारागृहे आसीत् तस्य पितृव्यः मुञ्जराजः तं कारागृहे स्थापयति। कारागृहे एव 20 वर्षपर्यन्तं सर्वाः विद्याः तत्र ये परिचिताः आसन् सर्वं विज्ञानं, विमानविज्ञानं, युद्धे अस्त्रशस्त्रविज्ञानम्, आयुधविज्ञानम् एवं रसविद्यां सर्वं ज्ञात्वा सः ग्रन्थान् बहून् रचितवान्। शतग्रन्थकर्ता धर्मशास्त्रे, ज्योतिषे, साहित्ये, व्याकरणे, विज्ञानशास्त्रे। तत्र विज्ञानशास्त्रे युक्तिकल्पतरुः सङ्ग्रामविजयोदयः इति ग्रन्थद्वयम् अस्माभिः बाल्ये अधीतम्। इदानीम् 80 संवत्सरेभ्यः अधिकं वयः मम विस्मृतिः जाता किञ्चित्, तथापि भोजराजस्य विषये मम स्मरणं विस्मृतिः न अभूत्। तस्मादिदानीं विज्ञापयामि यथा भोजराजस्य युक्तिकल्पतरुम् अधीत्य प्राचीन नौका रचना विचारम् इदानीन्तनाः केचन कुर्वन्ति, तथा विमानविषयेपि कुर्वन्तु। प्रायः तादृशविमानम् इदानीन्तन हेलिकाप्टर् भवति किल, तादृशमेव भवति इति मया सङ्ग्रामविजयोदय अध्ययनात् ज्ञातं। नाहं विज्ञानी, केवलं ग्रन्थम् अधीत्य किञ्चित् किञ्चित् जानामि। एवमेव वेदेष्वेव राकेट्, लोकान्तरगमनं, सूर्यमण्डलप्रतिगमनम् एतत् सर्वम् उपग्रहरूपविमानद्वारा भवतीति आरण्यके वेदे श्रूयते। त्युग्रोः भुज्यन् अश्विनोदमेघे रयिन्न कश्चिन्ममृवाम् अवाह तमोहथुः नौभिः आत्मन्वतीभिः अन्तरिक्षप्रुड्भिः अपोदकाभिः तिस्रः क्षपः त्रिरहातिर्यजद्भिः इत्यादि मंत्रेषु राकेट् उपग्रह विमानादि क्रमः, तत्र अश्वशक्ति विद्युत् कीदृशी आसीत्, कति भागाः आसन्, प्रथमं कियद्दूरं गच्छति एतत् नौका, आकाशनौका, पुनः नौकान्तरं कथं भवति, पुनः तृतीयनौका कीदृशी भवति, आत्मन्वती नौका। अत्र मनुष्याः नौकायां सन्ति। भुज्युर्नाम कश्चन, अश्विनी देवते द्वे, ते विमानविद्यायाः देवताः। भोजचरित्रेपि अश्विनी देवता प्रसङ्गः भवति। भोजराजस्य आरोग्याय औषधं दत्वा भोजराजेन ते ज्ञाताः अश्विनी देवताः पथ्यम् उक्त्वा गताः इति। एतेन अश्विनी देवताकं भरद्वाजतन्त्रम् एतत् सर्वं विमानशास्त्रादिकं सम्यगधीत्य पारदरसद्वारा, इदानीं पारदरसस्थाने थोरियम, यूरेनियम
इत्यादीनाम् उपयोगो भवति पारदस्य रूपान्तरमेव तत् इदमेव तेन दर्शितं लघुदारुमयं सुमहाविहगं परिकल्प्य च तत्र च पादरसम् इति तावता मया विज्ञापनं समाप्यते। खण्डशः खण्डशः अल्पं मया उक्तं तत् समग्रतया युष्माभिरधीत्य सम्यक् प्राचीनानां विज्ञानम् इदानीन्तनलोकेभ्यः प्रदर्श्यतामिति विज्ञापना इति अरयर् श्रीरामशर्मा रामानुजदासानुदासः मेलुकोटे। श्रीमते रामानुजाय नमः। भोजराजः दक्षिणभारतस्य पश्चिमभारतस्य पूर्वभारतस्य 6 संवत्सरपर्यन्तम् एक एव राजा आसीत्। तदा काश्मीरे अनन्तराजः उत्तरभागस्य सिन्धुप्रदेशादीनां पञ्जाबादीनां राजा आसीत्। तस्मिन् काले विदेशीयानाम् आक्रमणं द्वारकायाः उपरि आसीत्। तदा सैन्येन साकं गत्वा भोजराजः तान् नौकायुद्धेन विजित्य परास्तान् कृत्वा पुनः कृष्णस्य मन्दिरं स्थापयित्वा आगतः इति तस्य चरित्रम्। तस्मिन् समये द्राविडदेशात् मुञ्जराजस्य आस्थानविद्वान् दामोदरमिश्रः भोजराजस्य सहायकः द्वारकानगरे मुस्लिमानाम् आक्रमणसमये कृष्णस्य विग्रहं वस्त्रैराच्छाद्य रजकवेषेण वस्त्रशोधन रजकवेषेण तं विग्रहं बहिः नीत्वा रक्षितवान्। वस्त्राणां कूरम् इति द्राविडनामधेयम्। एवं कृष्णविग्रहस्य रक्षणं दामोदरमिश्रेण कृतम्। अतः भोजराजा काञ्चीपुरसमीपे कूरम् इति अग्रहारं तत्र दामोदरमिश्रं तत्र राजानञ्चकार। ब्राह्मणः राजा अधिपतिरासीत् कूराग्रहारस्य। अनन्तरं तत्पुत्रः कूरनाथः, तस्य राममिश्र इति नामधेयं। तस्य काले सः ब्राह्मणानां राज्यनिर्वाहः पापाय भवति। तस्मात् प्रजानामेव राज्यं भवतु इति स्वराज्यं प्रजाभ्येव दत्त्वा भगवतः रामानुजस्य आचार्यस्य शिष्यत्वं स्वीकृत्य कूरनाथः श्रीरङ्गम् आजगाम इति तस्य चरित्रम्। एतच्चरित्रं यमकरत्नाकरकाव्ये भवति। एवं भोजराजस्य द्वारकारक्षणकाले कूराग्रहार दामोदरमिश्रः कृष्णविग्रहं रक्षितवान् इति चरित्रम् एवं द्राविडदेशे प्रसिद्धं भवति। द्राविडाः कर्णाटकाः सर्वे भोजराजस्य अनुकूलाः आसन् इति अयं विषयः अस्माभिः न विस्मरणीयः। मया तत्र अल्पोऽल्पोऽंशः ज्ञातः। एकत्र इदानीं भोजराजविषये श्रावितः। ओम्।